ओम श्री गुरुभ्यो नमः। अस्माकं शास्त्राणि पुराणानि च आध्यात्मिक ज्ञानेन संपन्नानि। तत् ज्ञानम् अस्मान् सुलभतया बोधयितुं ज्ञानिनः सुभाषितानि रचितवन्तः। सुभाषितानां सन्देशाः आधुनिककाले अपि प्रस्तुताः उपयुक्ताः च। इदानीम् एकस्य सुन्दरसुभाषितस्य अर्थं जानामः। हमारे पुराणों में आध्यात्मिक ज्ञान का भंडार है। हमारे ज्ञानियों ने इन सुभाषितों की रचना की ताकि वे सुलभता से हम तक पहुंच पाए। आइए देखते हैं अगला सुभाषित। ओम श्री गुरुभ्यो नमः। सर्वेभ्यः संस्कृत दिनस्य शुभाशयाः। संस्कृत भाषायां सुभाषितानि इत्येतानि लोकप्रसिद्धानि बोधकानि च विशिष्ट रचनानि सन्ति। एतानि मधुराणि काव्यरचनानि भगवद्गीता वेदाः उपनिषदः इत्यादिषु ग्रन्थेषु निरुक्ते ज्ञाने आधारितानि। सुभाषितानां वाक्यार्थः वा अन्तरार्थः वा सर्वदा मानवानां हिताय एव भवति। अद्य मम भाषणस्य विषयः अस्ति एतत् सुभाषितम्। पद्माकरं दिनकरो विकचं करोति, चन्द्रो विकासयति कैरवचक्रपालम्। नाभ्यार्थितो जलतरोऽपि जलं ददाति, सन्तः स्वयं परहिते विहिदाभियोगाः। प्रथमम् एतस्य सुभाषितस्य वाक्यार्थं पश्यामः। प्रातःकाले दिनकरेण पङ्कजं विकास्यते, अपि च सायङ्काले शशिना कैरवपुष्पं विकास्यते। वर्षाकाले मेघाः अस्माकं कृते स्वयमेव जलं ददति। तदैव साधवः मानवानां प्रार्थनां विना सर्वदा हि मानवानां हिताय कार्यं कुर्वन्ति। सुभाषितस्य एषः वाक्यार्थः तु स्पष्टः। इदानीम् अस्य सुभाषितस्य अन्तरितं ज्ञानं जानामः। सुभाषिते सूर्यः चन्द्रः मेघाः च एते सर्वे निसर्गस्य अंशाः पञ्चभूतानि प्रति निर्दिशन्ति। भगवान् अस्य जगतः सृष्टिकर्ता। पञ्चभूतानि अपि भगवतः सृष्टिः। सूर्यकिरणः पङ्कजपुष्पं विकासयितुम् आवश्यकः। सायङ्काले यदा चन्द्रः उदेति तदा तस्य रश्मिना कैरवपुष्पं विकसति। सृष्टेः नियमानुसरेण ऋतूनां परिवर्तनं तु निश्चितम्। वर्षाकाले मेघाः स्वयमेव जलं ददति। कदाचित् वृष्टिः अल्पं पतेत्, किन्तु तदा अपि न्यूनातिन्यूना वृष्टिः तु निश्चयेन पतति। प्रकृतौ सर्वं नियमेन निरन्तरं च कस्यापि कामपि प्रार्थनां विना च जनकल्याणाय प्रचलति। इह जगति साधूनां वैशिष्ट्यं च स्थानं च पञ्चभूतानि इव स्तः। मानवस्य कल्याणाय यदा ईश्वरेण पञ्चभूतानि निर्मितानि तदैव साधवः अपि रचिताः। स्वामी शिवानन्दवर्यः, स्वामी चिन्मयानन्दवर्यः, श्रीरामकृष्णपरमहंसमहाभागः च एते सर्वे, अपि च एतेषां सदृश्याः अनेकाः महान्तः साधवः मानवकल्याणाय
कल्याणाय स्वस्य जीवनं समर्पितवन्तः। यद्यपि तेषामपि कुटुम्बजनाः आसन् तदापि ते स्वपरिवारेण सह न वसन्ति स्म यतः तेषां जन्म नरसेवार्थम् एव आसीत्। श्री शंकराचार्यवर्यः मातृगृहं त्यक्त्वा नरसेवां कर्तुं प्रस्थितवान्। माता तु निश्चितं भगवत्तुल्या अस्ति। श्री शंकराचार्यवर्यः पुत्र वियोगे विलपन्तीं वृद्धा मातरं मया नरसेवार्थं गन्तव्यम् इत्युक्त्वा गृहतः प्रस्थितः। संतानां सृष्टिः तु मानवकल्याणाय, अतः स्वपरिवारं प्रति कामपि आसक्तिं विना ते स्वजीवनं यापयन्ति। इदमेव अस्य सुभाषितस्य अन्तरितं ज्ञानम्। अस्माकं गुरुदेव श्री पद्मनाभन कृष्णदासवर्या अस्य सुभाषितस्य वास्तविकं अर्थं प्राप्य वयं कृतज्ञाः स्मः। गुरुचरणयोः समर्पितं इदं। धन्यवादाः।